श्रीगणेशाय नमः। अथ श्री शिवरक्षास्तोत्रम् विनियोगः। अस्य श्री शिवरक्षास्तोत्रमन्त्रस्य याज्ञवल्क्य ऋषिः श्री सदाशिवो देवता अनुष्टुप् छन्दः। श्री सदाशिव प्रीत्यर्थं शिवरक्षास्तोत्रपाठे विनियोगः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधना। गौरी विनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गंगाधरः शिरः पातु हालम् अर्धेन्दुशेखरः। नयने मदनध्वंसे कर्णो सर्पविभूषण। घ्राणं पातु पुरारात्रिः मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्दो विश्वधुरन्धरः। भुजो भूभारसंहर्ता करौ पातु पिनाकधिक्। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटी व्याघ्राञ्जिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः। ऊरो महेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फो पातु गणाधिपः। चरणौ करुणा सिन्धु सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्ष्यां यः सुकृते पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमवाप्नुयात्। ग्रहभूतपिशाचाद्या त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपतेः। भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत्। प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः। मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम्। यन्मङ्गलं कुमारस्य गिरिजा कल्पयत्पुरा। तारकं जेतुकामस्य तन्मे भवतु मङ्गलम्। मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः। मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलम्। गिरीन्द्रस्य च मेनाया त्रैलोकस्य तपः फले। पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम्। त्रिपुरं हन्तु कामस्य दिदक्षोरन्धकासुरम्। भवान्या यत्कृतं भर्तुस् तन्मे भवतु मङ्गलम्। ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम्। हारभूषणकेयूर लीलाभुजङ्गभूषयोः शिवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलम्। यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला। तयोः संसरणात् पुंसां
सर्वतो जयमङ्गलम्। पार्वत्युवाच शरीरार्धमहं शम्भोर्येन प्राप्स्यामि केशव तदिदानीं समाचक्ष्व स्तोत्रं शीघ्रफलप्रदम्। नारायण उवाच अस्ति गुह्यतमं गौरी नाम्नामष्टोत्तरं शतं शम्भोरहं प्रवक्ष्यामि पठतां शीघ्रकामदम्। श्रीविष्णुरुवाच ॐ शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गे विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशः शितिकण्ठः शिवाप्रियः उग्रः कपाले कामारे रन्दकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवचे कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयी मूर्तिर्नीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशोन्नगः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारात्रिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिस्ताणो रहिर्बुद्ध्यो दिगम्बरः अष्टमूर्तिर्नेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशु रजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिद्व्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिद्व्यक्तो सहस्राक्ष सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः विष्णुना कथितं पूर्वं पार्वत्या इष्टसिद्धये शङ्करस्य प्रिया गौरी जप्त्वा शम्भुप्रसादतम् त्रैलोक्यमनवहं देवी वर्षमेकं प्रयत्नतः अवापसा शरीरार्धं प्रसादाच्छूलपाणिनः यस्त्रिसन्ध्यं पठेन्नित्यं नाम्नामष्टोत्तरं शतं शतरुद्रतिरावृत्या यत्फलं लभते नरः तत्फलं प्राप्नुयान्नित्यमेकावृत्या न संशयः सकृद्वा नामभिपूज्य कुलकोटिं समुद्धरेत् बिल्वपत्रः प्रशस्तैश्च पुष्पैश्च तुलसीदलः तिलाक्षतैर्यजेध्यस्तु जीवन्मुक्तो न संशयः नाम्नामेषां पशुपते रेकमेवापवर्गदम् अन्येषां चावशिष्टानां फलं वक्तुं न शक्यते रत्नः कल्पितमासनं हिमजलः स्नानं च दिव्याम्बरम् नानारत्नविभूषितं मृगमदा मोदाङ्कितं चन्दनम् जाते चम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते रत्कल्पितं गृह्यताम् सौवर्णेन नवरत्नखण्डरचिते पात्रे घृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं
पानकम् शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलं ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलं वीणाभेरिमृदङ्गकाहलकला गीतं च नित्यं तथा साष्टाङ्गं प्रणतिः स्तुतिर्बहुविधा एतत्समस्तं मया सङ्कल्पेन समर्पितं तव विभो पूजाग्रहाण प्रभो आत्मा त्वं गिरिजामतिः सहचरः प्राणः शरीरं गृहं पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारः पदयोः प्रदक्षिणविधिः स्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम् करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा पराधं विहितमविहितं वा सर्वमेतच्छमस्व जय जय करुणाब्धे श्रीमहादेव शम्भो चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधना गौरी विनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसे कर्णो सर्पविभूषण घ्राणं पातु पुरारात्रिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्दो विश्वधुरन्धरः भुजो भूभारसंहर्ता करौ पातु पिनाकधिक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटी व्याघ्राञ्जिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः ऊरो महेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फो पातु गणाधिपः चरणो करुणासिन्धु सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्ष्यां यः सुकृते पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमवाप्नुयात् ग्रहभूतपिशाचाद्या त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम् यन्मङ्गलं कुमारस्य गिरिजा कल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम् मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलम्
गिरीन्द्रस्य च मेनाया त्रैलोकस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम्। त्रिपुरं हन्तु कामस्य दिदक्षोरन्धकासुरं भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलम्। ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम्। हारभूषणकेयूर लीलाभुजङ्गभूषयोः शिवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलम्। यः शिवो नामरूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलम्। पार्वत्युवाच शरीरार्धमहं शम्भोर्येन प्राप्स्यामि केशव तदिदानीं समाचक्ष्व स्तोत्रं शीघ्रफलप्रदम्। नारायण उवाच अस्ति गुह्यतमं गौरी नाम्नामष्टोत्तरं शतं शम्भोरहं प्रवक्ष्यामि पठतां शीघ्रकामदम्। श्रीविष्णुरुवाच ॐ शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गे विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशः शितिकण्ठः शिवाप्रियः उग्रः कपाले कामारे रन्दकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधे भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवचे कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयीमूर्तिर्नीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशोन्नगः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारात्रिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिस्ताणु रहिर्बुद्ध्यो दिगम्बरः अष्टमूर्तिर्नेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशु रजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिद्व्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिद्व्यक्तो सहस्राक्ष सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः विष्णुना कथितं पूर्वं पार्वत्या इष्टसिद्धये शङ्करस्य प्रिया गौरी जप्त्वा शम्भुप्रसादतम् त्रैलोक्यमनवहं देवी वर्षमेकं प्रयत्नतः अवापसा शरीरार्धं प्रसादाच्छूलपाणिनः यस्त्रिसन्ध्यं पठेन्नित्यं नाम्नामष्टोत्तरं शतं शतरुद्रतिरावृत्या यत्फलं लभते नरः तत्फलं प्राप्नुयान्नित्यमेकावृत्त्या न संशयः सकृद्वा नामभिपूज्य कुलकोटिं समुद्धरेत् बिल्वपत्रैः प्रशस्तैश्च पुष्पैश्च तुलसीदलैः
तिलाक्षतेर्यजेत्यस्तु जीवन्मुक्तो न संशयः। नाम्नामेषां पशुपते रेकमेवापवर्गदम् अन्येषां चावशिष्टानां फलं वक्तुं न शक्यते। रत्नः कल्पितमासनं हिमजलः स्नानं च दिव्याम्बरम् नानारत्नविभूषितं मृगमदा मोदाङ्कितं चन्दनम् जाते चम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते रत्कल्पितं गृह्यताम्। सौवर्णेन नवरत्नखण्डरचिते पात्रे घृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकम् शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलं ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु। छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलं वीणाभेरिमृदङ्गकाहलकला गीतं च नित्यं तथा साष्टाङ्गं प्रणतिः स्तुतिर्बहुविधा एतत्समस्तं मया सङ्कल्पेन समर्पितं तव विभो पूजाग्रहाण प्रभो। आत्मा त्वं गिरिजामतिः सहचरः प्राणः शरीरं गृहं पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारः पदयोः प्रदक्षिणविधि स्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम्। करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा पराधं विहितमविहितं वा सर्वमेतच्छमस्व। जय जय करुणाब्धे श्रीमहादेव शम्भो। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधना। गौरी विनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसे कर्णो सर्पविभूषण। घ्राणं पातु पुरारात्रिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्दो विश्वधुरन्धरः भुजो भूभारसंहर्ता करौ पातु पिनाकधिक्। हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राञ्जिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः ऊरो महेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फो पातु गणाधिपः चरणो करुणा सिन्धु सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्ष्यां यः सुकृते पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमवाप्नुयात्। ग्रहभूतपिशाचाद्या त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम्।
इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्ने लोचनो मम मङ्गलम् यन्मङ्गलं कुमारस्य गिरिजा कल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम् मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलम् गिरीन्द्रस्य च मेनाया त्रैलोकस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम् त्रिपुरं हन्तु कामस्य दिदक्षोरन्धकासुरम् भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलम् ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम् हारभूषणकेयूर लीलाभुजङ्गभूषयोः शिवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलम् यः शिवो नामरूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलम् पार्वत्युवाच शरीरार्धमहं शम्भोर्येन प्राप्स्यामि केशव तदिदानीं समाचक्ष्व स्तोत्रं शीघ्रफलप्रदम् नारायण उवाच अस्ति गुह्यतमं गौरी नाम्नामष्टोत्तरं शतं शम्भोरहं प्रवक्ष्यामि पठतां शीघ्रकामदम् श्रीविष्णुरुवाच ॐ शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गे विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशः शितिकण्ठः शिवाप्रियः उग्रः कपाले कामारे रन्दकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवचे कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयीमूर्तिर्नीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशोन्नगः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः इत्तिवासा पुरारात्रिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिस्ताणो रहिर्बुद्ध्यो दिगम्बरः अष्टमूर्तिर्नेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशु रजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिद्व्यग्रो
दक्षाध्वरहरोहरः भगनेत्रभिदव्यक्तो सहस्राक्ष सहस्रपात् अपवर्गप्रदोऽनन्तः तारकः परमेश्वरः विष्णुना कथितं पूर्वं पार्वत्या इष्टसिद्धये शङ्करस्य प्रिया गौरी जप्त्वा शम्भुप्रसादतम् त्रैलोक्यमनवहं देवी वर्षमेकं प्रयत्नतः अवापसा शरीरार्धं प्रसादाच्छूलपाणिनः यस्त्रिसन्ध्यं पठेन्नित्यं नाम्नामष्टोत्तरं शतं शतरुद्रतिरावृत्या यत्फलं लभते नरः तत्फलं प्राप्नुयान्नित्यमेकावृत्त्या न संशयः सकृद्वा नामभिपूज्य कुलकोटिं समुद्धरेत् बिल्वपत्रः प्रशस्तैश्च पुष्पैश्च तुलसीदलः तिलाक्षतैर्यजेध्यस्तु जीवन्मुक्तो न संशयः नाम्नामेषां पशुपते रेकमेवापवर्गदम् अन्येषां चावशिष्टानां फलं वक्तुं न शक्यते रत्नः कल्पितमासनं हिमजलः स्नानं च दिव्याम्बरम् नानारत्नविभूषितं मृगमदा मोदाङ्कितं चन्दनं जाते चम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते रत्कल्पितं गृह्यताम् सौवर्णे नवरत्नखण्डरचिते पात्रे घृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकं शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलं ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलं वीणाभेरिमृदङ्गकाहलकला गीतं च नित्यं तथा साष्टाङ्गं प्रणतिः स्तुतिर्बहुविधा एतत्समस्तं मया सङ्कल्पेन समर्पितं तव विभो पूजाग्रहाण प्रभो आत्मा त्वं गिरिजामतिः सहचरः प्राणः शरीरं गृहं पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारः पदयोः प्रदक्षिणविधि स्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम् करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा पराधं विहितमविहितं वा सर्वमेतच्छमस्व जय जय करुणाब्धे श्रीमहादेव शम्भो चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधना गौरी विनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरः शिरः पातु हालम् अर्धेन्दुशेखरः नयने मदनध्वंसे कर्णो सर्पविभूषण घ्राणं पातु पुरारात्रिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्दो विश्वधुरन्धरः भुजो भूभारसंहर्ता करौ पातु पिनाकधिक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु
कटिव्याघ्राञ्जिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः ऊरो महेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फो पातु गणाधिपः चरणो करुणा सिन्धु सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्ष्यां यः सुकृते पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमवाप्नुयात् ग्रहभूतपिशाचाद्या त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। मङ्गलं भगवान् शम्भुर्मङ्गलं पुरुषासनः मङ्गलं सोमसूर्याग्नि लोचनो मम मङ्गलम् यन्मङ्गलं कुमारस्य गिरिजा कल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम् मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलम् गिरीन्द्रस्य च मेनाया त्रैलोकस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम् त्रिपुरं हन्तु कामस्य दिदक्षोरन्धकासुरं भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलम् ईश्वराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम् हारभूषणकेयूर लीलाभुजङ्गभूषयोः शिवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलम् यः शिवो नामरूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलम् पार्वत्युवाच शरीरार्धमहं शम्भोर्येन प्राप्स्यामि केशव तदिदानीं समाचक्ष्व स्तोत्रं शीघ्रफलप्रदम् नारायण उवाच अस्ति गुह्यतमं गौरी नाम्नामष्टोत्तरं शतं शम्भोरहं प्रवक्ष्यामि पठतां शीघ्रकामदम् श्रीविष्णुरुवाच ॐ शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गे विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशः शितिकण्ठः शिवाप्रियः उग्रः कपाले कामारे रन्दकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवचे कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयीमूर्तिर्नीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः
पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशोन्नगः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारात्रिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिस्ताणो रहिर्बुद्ध्यो दिगम्बरः अष्टमूर्तिर्नेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशु रजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिद्व्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिद्व्यक्तो सहस्राक्ष सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः विष्णुना कथितं पूर्वं पार्वत्या इष्टसिद्धये शङ्करस्य प्रिया गौरी जप्त्वा शम्भुप्रसादम् त्रैलोक्यमनवहं देवी वर्षमेकं प्रयत्नतः अवापसा शरीरार्धं प्रसादाच्छूलपाणिनः यस्त्रिसन्ध्यं पठेन्नित्यं नाम्नामष्टोत्तरं शतं शतरुद्रतिरावृत्या यत्फलं लभते नरः तत्फलं प्राप्नुयान्नित्यमेकावृत्त्या न संशयः सकृद्वा नामभिपूज्य कुलकोटिं समुद्धरेत् बिल्वपत्रः प्रशस्तैश्च पुष्पैश्च तुलसीदलः तिलाक्षतैर्यजेध्यस्तु जीवन्मुक्तो न संशयः नाम्नामेषां पशुपते रेकमेवापवर्गदम् अन्येषां चावशिष्टानां फलं वक्तुं न शक्यते रत्नः कल्पितमासनं हिमजलः स्नानं च दिव्याम्बरम् नानारत्नविभूषितं मृगमदा मोदाङ्कितं चन्दनम् जाते चम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते रत्कल्पितं गृह्यताम् सौवर्णे नवरत्नखण्डरचिते पात्रे घृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकं शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलं ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलं वीणाभेरिमृदङ्गकाहलकला गीतं च नित्यं तथा साष्टाङ्गं प्रणतिः स्तुतिर्बहुविधा एतत्समस्तं मया सङ्कल्पेन समर्पितं तव विभो पूजाग्रहाण प्रभो आत्मा त्वं गिरिजामतिः सहचरः प्राणः शरीरं गृहं पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारः पदयोः प्रदक्षिणविधि स्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम् करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा पराधं विहितमविहितं वा सर्वमेतच्छमस्व जय जय करुणाब्धे श्रीमहादेव शम्भो।